अथैकसप्ततितमोऽध्यायः। श्रीशुक उवाच। इत्युदीरितमाकर्ण्य देवर्षेरुद्धवो ब्रवीत्। सभ्यानां मतमाज्ञाय कृष्णस्य च महामतिः। उद्धव उवाच। यदुक्तं ऋषिणा देव साचिव्यं यक्ष्यतस्त्वया। कार्यं पैतृष्वसे यस्य रक्षा च शरणैषिणाम्। यष्टव्यं राजसूयेन दिक्चक्रजयिना विभो। अतो जरासुतजय उभयार्थो मतो मम। अस्माकं च महानर्थो ह्येतेनैव भविष्यति। यशश्च तव गोविन्द राज्ञो बद्धान् विमुञ्चतः। स वै दुर्विषहो राजा नागायुतसमो बले। बलिनामपि चान्येषां भीमं समबलं विना। द्वैरथे स तु जेतव्यो मा शताक्षौहिणीयुतः। ब्रह्मण्योऽभ्यर्थितो विप्रैर्न प्रत्याख्याति कर्हिचित्। ब्रह्मवेषधरो गत्वा तं भिक्षेत वृकोदरः। हनिष्यति न सन्देहो द्वैरथे तव सन्निधौ। निमित्तं परमीशस्य विश्वसर्गनिरोधयोः। हिरण्यगर्भः शर्वश्च कालस्यारूपिणस्तव। गायन्ति ते विशदकर्म गृहेषु देव्यो राज्ञां स्वशत्रुवधमात्मविमोक्षणं च। गोप्यश्च कुञ्जरपतेर्जनकात्मजायाः पित्रोश्च लब्धशरणा मुनयो वयं च। जरासन्धवधः कृष्ण भूर्यर्थायोपकल्पते। प्रायः पाकविपाकेन तव चाभिमतः क्रतुः। श्रीशुक उवाच। इत्युद्धववचो राजन् सर्वतो भद्रमच्युतं। देवर्षिर्यदुवृद्धाश्च कृष्णश्च प्रत्यपूजयन्। अथादिशत्प्रयाणाय भगवान् देवकीसुतः। भृत्यान् दारुकजैत्रादीननुज्ञाप्य गुरून् विभुः। निर्गमय्यावरोधान् स्वान् ससुतान् सपरिच्छदान्। सङ्कर्षणमनुज्ञाप्य यदुराजं च शत्रुहन्। सूतोपनीतं स्वरथम् आरुहद्गरुडध्वजम्। ततो रथद्विपभटसादिनायकैः करालया परिवृत आत्मसेनया। मृदङ्गभेर्यानकशङ्खगोमुखैः प्रघोषघोषितककुभो निराक्रमत्। नृवाजिकाञ्चनशिबिकाभिरच्युतं सहात्मजः पतिमनुसुव्रता ययुः। वराम्बराभरणविलेपनस्रजः सुसंवृता नृभिरसि चर्मपाणिभिः। नरोष्ट्रगो महिषखराश्वतर्यनः करेणुभिः परिजनवारयोषितः। स्वलङ्कृताः कटकुटिकम्बलाम्बराद्युपस्करा ययुरधियुज्य सर्वतः। बलं बृहध्वजपटछत्रचामरैर्वरायुधाभरणकिरीटवर्मभिः। दिवांशुभिस्तुमुलरवं बभौरवेर्यथार्णवः क्षुभिततिमिङ्गिलोर्मिभिः। अथो मुनिर्यदुपतिना सभाजितः प्रणम्य तं हृदि विदधद्विहायसा। निशम्य तद्व्यवसितमाहृतार्हणो मुकुन्दसन्दर्शननिर्वृतेन्द्रियः। राजदूतमुवाचेदं भगवान् प्रीणयन् गिरा। मा भैष्टदूत भद्रं वो घातयिष्यामि मागधम्। इत्युक्तः प्रस्थितो दूतो यथा वदवदन् नृपान्। तेऽपि सन्दर्शनं शौरेः प्रत्यैक्षण्यन्मुमुक्षवः। आनर्तसौवीरमरुंस्तीर्त्वा विनशनं हरिः। गिरीन्नदिरतीयाय पुरग्रामव्रजाकरान्। ततो दृशद्वतीं तीर्त्वा मुकुन्दोऽथ सरस्वतीं। पञ्चालानथ मत्स्यांश्च शक्रप्रस्थमथागमत्। तमुपागतमाकर्ण्य प्रीतो दुर्दर्शनं नृणाम्। अजातशत्रुर्निरगात् सोपाध्यायः सुहृद्वृतः। गीतवादित्रघोषेण ब्रह्मघोषेण भूयसा। अभ्ययात् स ऋषिकेशं प्राणः प्राणमिवाद्रुतः। दृष्ट्वा विक्लिन्नहृदयः कृष्णं स्नेहेन पाण्डवः। चिराद्दृष्टं प्रियतमं सस्वजेथ पुनः पुनः। दोर्भ्यां परिष्वज्य रमामलालयं मुकुन्दगात्रं नृपतिर्हताशुभः। लेभे परां निर्वृतिमश्रुलोचनो हृष्यत्तनुर्विस्मृतलोकविभ्रमः। तं मातुलेयं परिरभ्य निर्वृतो भीमः स्मयन् प्रेम जवाकुलेन्द्रियः। यमौ किरीटी च सुहृत्तमं मुदा प्रवृद्धबाष्पाः परिरेभिरेच्युतम्। अर्जुनेन परिष्वक्तो यमाभ्यामभिवादितः। ब्राह्मणेभ्यो नमस्कृत्य वृद्धेभ्यश्च यथार्हतः। मानितो मानयामास कुरु सृञ्जय कैकयान्। सूतमागधगन्धर्वा वन्दिनश्चोपमन्त्रिणः। मृदङ्गशङ्खपटः वीणापणवगोमुखैः।
ब्राह्मणाश्चारविन्दाक्षं तुष्टुर्नन्दृतुर्जगुः एवं सुहृद्भिः पर्यस्तः पुण्यश्लोकशिखामणिः संस्तूयमानो भगवान् विवेशालङ्कृतं पुरं संसिक्तवर्त्मकरिणां मदगन्धतो यैश्चित्रध्वजैः कनकतोरणपूर्णकुम्भैः मृष्टात्मभिर्नवदुकूलविभूषणस्रग्गन्धैर्नृभिर्युवतिभिश्च विराजमानम् उद्दीप्तदीपबलिभिः प्रतिसद्मजालनिर्यातधूपरुचिरं विलसत्पताकम् मूर्धन्यहेमकलशैरजतोरुशृङ्गैर्जुष्टं ददर्श भवनैः कुरु राजधाम प्राप्तं निशम्य नरलोचनपानपात्रमौत्सुक्यविश्लथितकेशदुकूलबन्धाः सद्यो विसृज्य गृहकर्मपतींश्च तल्पे द्रष्टुं ययुर्युवतयः स्मन्नरेन्द्रमार्गे तस्मिन् सुसङ्कुल इभाश्वरथद्विपद्भिः कृष्णं सभार्यमुपलभ्य गृहाधिरूढाः नार्यो विकीर्य कुसुमैर्मनसोपगुह्य सुस्वागतं विदधुरुत्स्मयवीक्षितेन ऊचु स्त्रियः पथि निरीक्ष्य मुकुन्दपत्नीस्तारा यथोडुपसः किमकार्यमूभिः यच्चक्षुषां पुरुषमौलिरुदारहास लीलावलोककलयोत्सवमातनोति तत्र तत्रोपसङ्गम्य पौरा मङ्गलपाणयः चक्रुस्सपर्यां कृष्णाय श्रेणीमुख्या हतैन सह अन्तःपुरजनैः प्रीत्या मुकुन्दः फुल्ललोचनैः ससम्भ्रमैरभ्युपेतः प्राविशद्राजमन्दिरं पृथा विलोक्य भ्रात्रेयं कृष्णं त्रिभुवनेश्वरं प्रीतात्मोत्थाय पर्यङ्कात् सस्नुषा परिषस्वजे गोविन्दं गृहमानीय देवदेवेशमादृतः पूजायां नाविदत्कृत्यं प्रमोदोपहतो नृपः पितृश्वशुर्गुरुस्त्रीणां कृष्णश्चक्रेऽभिवादनं स्वयं च कृष्णया राजन् भगिन्या चाभिवन्दितः श्वश्र्वा सञ्चोदिता कृष्णा कृष्णपत्नीश्च सर्वशः आनर्च रुक्मिणीं सत्यां भद्रां जाम्बवतीं तथा कालिन्दीं मित्रविन्दां च शैब्यां नाग्नजितीं सतीम् अन्याश्चाभ्यागता यास्तु वासः स्रङ्मण्डनादिभिः सुखं निवासयामास धर्मराजो जनार्दनं ससैन्यं सानुगामात्यं सभार्यं च नवं तर्पयित्वा खाण्डवेन वह्निं फाल्गुनसंयुतः मोचयित्वा मयं येन राज्ञे दिव्या सभा कृता उवास कतिचिन्मासान् राज्ञः प्रियचिकीर्षया विहरन् रथमारुह्य फाल्गुनेन भटैर्वृतः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे कृष्णस्येन्द्रप्रस्थगमनं नामैकसप्ततितमोऽध्यायः।